अथ एकचत्वारिंशोऽध्यायः। सिंहराशेः मघानक्षत्रस्य द्वितीयचरणम्। शिव उवाच। अयोध्यानगरा देवी योजनोपरि वल्लभे, दक्षिणे नन्दिना ग्रामे वसन्ति बहवो जनाः। द्विजस्तत्र वसत्येको मध्यवेश्यारतः सदा, परस्त्रीलम्पटो नित्यं मध्यमांसरतस्तथा। नामतो मित्रशर्मेति तस्य पत्नी तु कर्कशा, प्रत्यहं द्यूतकरणे व्ययं कुर्यात् दिने दिने। एवं बहुगते काले तस्य मृत्युरभूत्पुरा, पश्चान्मृता तु तत्पत्नी कर्कशा दुःखदायिनी। यमस्य किङ्करैरेव निक्षिप्तो नरकार्णवे, सप्ततिर्वै सहस्राणि वर्षाणि सुरवल्लभे। भुक्तं नरकजं दुःखं दम्पतीभ्यां तदा शिवे, ततः पापक्षये देवी श्वानयोनिरभूत्पुरा। श्वानयोनिं ततो भुक्त्वा शूकरो निर्जने वने, मानुषस्य पुनर्योनिं मध्यदेशे ततो लभत्। नन्दीग्रामफला देवी धनधान्यसमन्वितः, परस्त्रीलम्पटो देवी पादपीडा प्रजायते। मद्यपानफला देवी गर्भपातः पुनः पुनः, बह्व्यः कन्याः प्रजाताश्च बहुस्त्रीगमनात् प्रिये। पुत्रस्य मरणं देवी जातं वेश्यासु सङ्गमात्, पूर्वजन्मकृतं पापं पुण्यं च गिरिजेवरे। मानुषेणैव भुज्यन्ते मृत्युलोके सुरेश्वरी, अस्य शान्तिं प्रवक्ष्यामि यथार्थशृणु भामिनी। गृहवित्ताष्टमं भागं ब्राह्मणाय समर्पयेत्, वापि कूपतडागेषु जीर्णोद्धारः प्रयत्नतः। माघकार्तिकवैशाखे श्रावणे च विशेषतः, प्रत्यब्धे भोजयेद् विप्रान् श्रोत्रियान् वेदपारगान्। गायत्री जातवेदाभ्यां द्विलक्षं जपमाचरेत्, जपतो हवनं तद्वत् तर्पणं मार्जनं तथा। महाभारतमाख्यानं श्रुत्वा पापं व्यपोहति, दशवर्णाः प्रदातव्याः पूर्वपापविशुद्धये। एवं कृते वरारोहे सर्वरोगः प्रणश्यति, पुत्रो भवति भो देवी वन्द्या त्वं च प्रणश्यति। काकवन्द्या च या नारी पुनः पुत्रमवाप्नुयात्, कन्यकानैव जायन्ते धनवृद्धिर्भवेत् किल। पूर्वजन्मकृतं पापं क्षयं याति न चान्यथा, इह लोके सुखी भूयात् पुनः पापं न बाधते। इति एकचत्वारिंशोऽध्यायः।